अथ हनुमत् कवचम्। अस्य श्री हनुमत् दिव्य कवच स्तोत्र मंत्रस्य अनुष्टुप् छन्दः। श्री राम ऋषिः श्री हनुमान देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानीति मंत्रः। मर्कटराडीति कीलकं वज्रकायेति कवचम् बलवानीति योनिः दृष्टायुधेति अस्त्रम्। अथ ध्यानम् ध्यायेद् बालदिवाकरद्युतिनिभं देवारीदर्पापहम् देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचा सुग्रीवादि समस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बर अलङ्कृतम्। अथ कवचम् प्राच्यां वज्रतनुः पातु आग्नेयाम् अग्निनाजिता यां यां पातु अंजनी पुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घना वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशा पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशं पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधक त्रिशिरोघ्नः शिरः पातु भालं भाले क्षणः प्रभु कर्णौ पात्वी प्रकर्णस्यास्तथा क्षणयक्ष संहरः हनुमान मे हनु पातु नासिकाघ्नं मनासिजेत् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान् नखायुधः पातु किङ्किणी भञ्जतस्तनौ वक्षः पातु समवक्षघ्नो महोदरं हरोदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निज शक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यास्वतलिङ्गकः उरु पातु हितस्योरु भञ्जनो ग्राम सत्वरः स्थूलं जाङ्घ्याख्य संहारः पातु मे जङ्घयोरद्वयोः दैत्यानां शीर्ष विनश्यस्त पादः पातु निसम्पदो यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहवयध्वंसी रोमकूपानि पातु मे अनहि पातु हितावद्भ्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायणीव दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले मीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत कवचमयस्तु पठेद विद्वान् वीक्षणाः तत्फलं पुरतः सर्वं
वक्ष्यामिह मुनीश्वर। प्राच्यां वज्रतनुः पातु आग्नेयाम् अग्निनाजिता। यां यां पातु अञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशा। पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीशं पातु पातु यत्नेन नान्यथा। ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभो। कर्णौ पात्विप्रकर्णस्यास्तथा क्षणयक्षसंहरः। हनुमान् मे हनुं पातु नासिकाघ्नं मनासिजेत्। चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा। शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः। नखान् नखायुधः पातु किङ्किणीभञ्जतस्तनौ। वक्षः पातु समवक्षघ्नो महोदरं हरोदरम्। केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्याश्वतलिङ्गकः। उरु पातु हितस्योरु भञ्जनो ग्रामसत्वरः। स्थूलं जाङ्घ्याख्यसंहारः पातु मे जङ्घयोरद्वयोः। दैत्यानां शीर्षविनश्यस्त पादः पातु निसम्पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाहवयध्वंसी रोमकूपानि पातु मे। अनहि पातु हितावद्भ्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्धानकारिण्यां रामायणीव दत्तवान्। संग्रामे तु महामोहान् सर्वदा सर्वतो जय। जले ग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले मीमाग्रजः पातु गिरो गिरिवनेश्वरः। संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदलीवनमन्दिरः। हनुमत कवचमयस्तु पठेद विद्वान् वीक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामिह मुनीश्वर। प्राच्यां वज्रतनुः पातु आग्नेयाम् अग्निनाजिता। यां यां पातु अञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशा। पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीशं पातु पातु यत्नेन नान्यथा। ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभो। कर्णौ पात्विप्रकर्णस्यास्तथा क्षणयक्षसंहरः।
हनुमान मे हनु पातु नासिकाघ्नं मनासिजेत् चतुर्वक्त्र हरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान् नखायुधः पातु किङ्किणीभञ्जतस्तनौ वक्षः पातु समवक्षघ्नौ महोदरं हरोदरम् केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्याश्वतलिङ्गकः उरु पातु हितस्योरु भञ्जनो ग्रामसत्वरः स्थूलं जाङ्घ्याख्यसंहारः पातु मे जङ्घयोरद्वयोः दैत्यानां शीर्षविनश्यस्त पादः पातु निसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहवयध्वंसी रोमकूपानि पातु मे अनहि पातु हितावद्भ्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायणीव दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले मीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत् कवचमयस्तु पठेद विद्वान् वीक्षणाः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर प्राच्यां वज्रतनुः पातु आग्नेयाम् अग्निनाजितः यां यां पातु अञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशं पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभो कर्णौ पात्वी प्रकर्णस्यास्तथा क्षणयक्षसंहरः हनुमान मे हनु पातु नासिकाघ्नं मनासिजेत् चतुर्वक्त्र हरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान् नखायुधः पातु किङ्किणीभञ्जतस्तनौ वक्षः पातु समवक्षघ्नौ महोदरं हरोदरम् केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः
गुदम रक्त गुदः पातु गुह्यं गुह्यास्वतलिङ्गकः उरूपात्पुहितस्योरु भञ्जनो ग्राम सत्वरः स्थूलं जाङ्घ्याख्य संहारः पातु मे जङ्घयोरद्वयोः दैत्यानां शीर्ष विनश्यस्त पादः पात्वनिसम्पदो यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहवयध्वंसी रोमकूपानि पातु मे अनहि पातु हितावद्भ्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायणीव दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले मीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत् कवचमयस्तु पठेद विद्वान् वीक्षणाः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर प्राच्यां वज्रतनुः पातु आग्नेयाम् अग्निनाजितः यां यां पातु अंजनी पुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामी सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभु कर्णौ पात्वी प्रकर्णस्यास्तथा क्षणयक्षसंहरः हनुमान् मे हनु पातु नासिकाघ्नं मनासिजेत् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान् नखायुधः पातु किङ्किणी भञ्जतस्तनौ वक्षः पातु समवक्षघ्नो महोदरं हरोदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यास्वतलिङ्गकः उरूपात्पुहितस्योरु भञ्जनो ग्राम सत्वरः स्थूलं जाङ्घ्याख्य संहारः पातु मे जङ्घयोरद्वयोः दैत्यानां शीर्ष विनश्यस्त पादः पात्वनिसम्पदो यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहवयध्वंसी रोमकूपानि पातु मे अनहि पातु हितावद्भ्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायणीव दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत्
स्थले मीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत् कवचमयस्तु पठेद विद्वान् वीक्षणाः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर प्राच्यां वज्रतनुः पातु आग्नेयाम् अग्निनाजिता यां यां पातु अञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणाः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनाः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशा पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामी सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधक त्रिशिरोघ्नः शिरः पातु भालं भाले क्षणः प्रभु कर्णौ पात्वी प्रकर्णस्यास्तथा क्षणयक्ष संहरः हनुमान् मे हनु पातु नासिकाघ्नं मनासिजेत् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान् नखायुधः पातु किङ्किणी भञ्जतस्तनौ वक्षः पातु समवक्षघ्नो महोदरं हरोदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निज शक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्याश्वतलिङ्गकः उरु पातु हितस्योरु भञ्जनो ग्राम सत्वरः स्थूलं जाङ्घ्याख्य संहारः पातु मे जङ्घयोरद्वयोः दैत्यानां शीर्ष विनश्यस्त पादः पातु निसम्पदो यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहवयध्वंसी रोमकूपानि पातु मे अनहि पातु हितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायणीव दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तक्रात् स्थले मीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत् कवचमयस्तु पठेद विद्वान् वीक्षणाः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर प्राच्यां वज्रतनुः पातु आग्नेयाम् अग्निनाजिता यां यां पातु अञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणाः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनाः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशा पातु लक्ष्मणशोकघ्नो
गमनः सर्वदा महान् ऐसा न्यामी सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधक त्रिशिरोघ्नः शिरः पातु भालं भाले क्षणः प्रभो कर्णौ पात्वी प्रकर्णस्यास्तथा क्षणयक्ष संहरः हनुमान मे हनु पातु नासिकाघ्नं मनासिजेत् चतुर्वक्त्र हरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्य जिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारक अङ्गुलिः पातु रामस्य वर्णाङ्गुलियधारक नखान् नखायुधः पातु किङ्किणी भञ्जतस्तनौ वक्षः पातु समवक्षघ्नो महोदरं हरोदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निज शक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्याश्वतलिङ्गकः उरु पातु हितस्योरु भञ्जनो ग्राम सत्वरः स्थूलं जाङ्घ्याख्य संहारः पातु मे जङ्घयोरद्वयोः दैत्यानां शीर्ष विनश्यस्त पादः पातु निसम्पदो यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहवयध्वंसी रोमकूपानि पातु मे अनहि पातु हितावद्भ्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारिण्यां रामायणीव दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले मीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत कवचमयस्तु पठेद विद्वान् वीक्षणः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर प्राच्यां वज्रतनुः पातु आग्नेयाम् अग्निनाजितः यां यां पातु अंजनी पुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐसा न्यामी सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधक त्रिशिरोघ्नः शिरः पातु भालं भाले क्षणः प्रभो कर्णौ पात्वी प्रकर्णस्यास्तथा क्षणयक्ष संहरः हनुमान मे हनु पातु नासिकाघ्नं मनासिजेत् चतुर्वक्त्र हरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्य जिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलियधारकः
नखान् नखायुधः पातु किङ्किणी भञ्जतस्तनौ वक्षः पातु समवक्षघ्नो महोदरं हरोदरम् केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निज शक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्याश्वतलिङ्गकः उरु पातु हितस्योरु भञ्जनो ग्राम सत्वरः स्थूलं जाङ्घ्याख्यसंहारः पातु मे जङ्घयोरद्वयोः दैत्यानां शीर्षविनश्यस्त पादः पात्वनिसम्पदो यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहवयध्वंसी रोमकूपानि पातु मे अनहि पातु हितावद्भ्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायणीव दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले मीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत् कवचमयस्तु पठेद विद्वान् वीक्षणाः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर प्राच्यां वज्रतनुः पातु आग्नेयाम् अग्निनाजितः यां यां पातु अञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामी सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभु कर्णौ पात्वी प्रकर्णस्यास्तथा क्षणयक्षसंहरः हनुमान् मे हनु पातु नासिकाघ्नं मनासिजेत् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान् नखायुधः पातु किङ्किणी भञ्जतस्तनौ वक्षः पातु समवक्षघ्नो महोदरं हरोदरम् केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निज शक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्याश्वतलिङ्गकः उरु पातु हितस्योरु भञ्जनो ग्राम सत्वरः स्थूलं जाङ्घ्याख्यसंहारः पातु मे जङ्घयोरद्वयोः दैत्यानां शीर्षविनश्यस्त पादः पात्वनिसम्पदो यत्नेन सर्वकर्माणि
मर्मज्ञः पातु सर्वदा रक्तरोमाहवयध्वंसी रोमकूपानि पातु मे अनहि पातु हितावद्भ्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायणीव दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले मीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत् कवचं यस्तु पठेद विद्वान् वीक्षणाः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर प्राच्यां वज्रतनुः पातु आग्नेयाम् अग्निनाजितः यां यां पातु अञ्जनी पुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामी ससम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभो कर्णौ पात्वी प्रकर्णस्यास्तथा क्षणयक्षसंहरः हनुमान् मे हनु पातु नासिकाघ्नं मनासिजेत् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान् नखायुधः पातु किङ्किणी भञ्जतस्तनौ वक्षः पातु समवक्षघ्नो महोदरं हरोदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्याश्वतलिङ्गकः उरु पातु हितस्योरु भञ्जनो ग्राम सत्वरः स्थूलं जाङ्घ्याख्यसंहारः पातु मे जङ्घयोरद्वयोः दैत्यानां शीर्षविनश्यस्त पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहवयध्वंसी रोमकूपानि पातु मे अनहि पातु हितावद्भ्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायणीव दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले मीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत् कवचं यस्तु पठेद विद्वान् वीक्षणाः तत्फलं पुरतः सर्वं
वक्ष्यामिह मुनीश्वर। प्राच्यां वज्रतनुः पातु आग्नेयाम् अग्निनाजिता। यां यां पातु अञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः। पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा। ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभु। कर्णौ पात्वी प्रकर्णस्यास्तथा क्षणयक्षसंहरः। हनुमान मे हनु पातु नासिकाघ्नं मनासिजेत्। चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा। शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः। नखान् नखायुधः पातु किङ्किणीभञ्जतस्तनौ। वक्षः पातु समवक्षघ्नो महोदरं हरोदरम्। केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्याश्वतलिङ्गकः। उरु पातु हितस्योरु भञ्जनो ग्राम सत्वरः। स्थूलं जाङ्घ्याख्यसंहारः पातु मे जङ्घयोरद्वयोः। दैत्यानां शीर्षविनश्यस्त पादः पातु निसम्पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाहवयध्वंसी रोमकूपानि पातु मे। अनहि पातु हितावध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्धानकारण्यां रामायणीव दत्तवान्। संग्रामे तु महामोहान् सर्वदा सर्वतो जयः। जले ग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले मीमाग्रजः पातु गिरौ गिरिवनेश्वरः। संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदलीवनमन्दिरः। हनुमत् कवचमयस्तु पठेद् विद्वान् वीक्षणाः। तत्फलं पुरतः सर्वं वक्ष्यामिह मुनीश्वर।